भवत्प्रभावा विदुरा हि गोपात् स्तरुप्रपादादिकमत्र गोष्ठे अहेतुमुत्पादगणं विशङ्क्य प्रयातुमन्यत्र मनो वितेनुः तत्रोपनन्दाभिधगोपवर्यो जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति। बृहद्वनं तत्खलु नन्दमुख्या विधाय गोष्ठीनमधक्षणेन त्वदन्वितत्वज्जननी निविष्ट गरिष्ठया नानुगता विचेलुः अनोमनोज्ञध्वनिद्धेनुपाळी घुर प्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीश नन्दत्प्रसूनकुन्दप्रमुखद्रुमौघम् अमोदधास्याद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवागनिर्व्यूढनिवासभेदेष्वशेष गोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाळी विमर्शिता पर्यगलोकधास्त्वम् अराळमार्गागतनिर्मलापां मराळकूजाकृतनर्मलापां निरन्तरस्मेर सरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम् मयूरगेगाशतलोभनीयं मयूघमालाशबलं मणीनां विरिञ्जलोकस्पृशमुच्चशृङ्गैर्गिरिञ्जगोवर्धनमैक्षधास्त्वम् समं ततो गोपकुमारकैस्त्वं समन्दतो यत्र वनान्दमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवतीमिवैकाम् तथा विधेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् सरामोधकुमारकैस्त्वं समीरगेहाधिपपाहि रोगात्।